शशभृतो वत्मा पुनर्जन्मनाम् आत्मेत्यात्मविदां क्रतुश्च यजतां भर्तामरज्योतिषां लोकानां प्रलयोद्भवस्थितिविभुश्चानेकधा यश्रुतौ वाचन्नः सददात्वनेककिरणस्त्रैलोक्यदीपो रविः। इदानीं होराशास्त्रस्य परिचयः इति आरम्भे वर्तते अध्ययनभागे। तत्र किञ्चिदिव पश्यामः वयं। तत्र होराशब्दस्य निष्पत्तिः कथं जातम् इत्यत्र अस्मिन्नेव ग्रन्थे बृहज्जातके वराहमिहिराचार्यः एवं कथयति यत् होरेत्यहोरात्र विकल्पमेके वाञ्छन्ति पूर्वा परवर्णलोपात् इति। अर्थात् अहोरात्रम् इति यः शब्दः तत्र आद्यक्षरस्य अन्त्याक्षरस्य च लोपात् होराशब्दस्य निष्पत्तिः भवति इति तस्य मतं, तस्य अभिप्रायः। तत्रापि वाञ्छन्ति एके इत्यनेन केचित् जनाः। हरि ओम्। क्षम्यतां महोदय, कृपया फल्कं किञ्चित् विस्तारयतु। किं करणीयम्? फल्कं कृपया किञ्चित् विस्तारयतु। इदानीं न्यूना अस्ति, सूक्ष्ममस्ति। इदानीं दृश्यते वा? धन्यवादः। इदानीं सम्यक् अस्ति वा? इदानीं सम्यक् अस्ति। होरेत्यहोरात्र विकल्पमेके वाञ्छन्ति पूर्वा परवर्णलोपात्। एके अहोरात्र शब्दस्य पूर्वापरवर्णलोपात् होरा इति शब्दस्य व्युत्पत्तिं वाञ्छन्ति, कथयन्ति। एके इत्यनेन केचन जनाः इति। तस्य स्वमतं किमिति साक्षात् न वदति, किन्तु केचन जनाः एवम् अभिप्रायं प्रकटयन्ति। कथम्? अहोरात्र शब्दात् होरा शब्दस्य निष्पत्तिः इति। तत् कथम् इत्युक्ते अहोरात्रम् इत्यस्मिन् शब्दे आद्यक्षरः वर्तते अवर्णः, अन्त्याक्षरः वर्तते त्रवर्णः। तयोः द्वयोः वर्णयोः लोपात् मध्ये विद्यमानयोः अक्षरयोः स्थितिः अर्थात् होरा इति शिष्यते। एवं होरा शब्दस्य निष्पत्तिः इति अत्र एकस्मिन् श्लोके बृहज्जातके एव उक्तमस्ति। एवं होरा शब्दः निष्पन्नः इति होरा शब्दस्य कश्चन परिचयः अत्र दत्तः। व्याख्यानम् एवं दत्तमस्ति यथा यस्य शास्त्रस्य अध्ययनेन सामान्यः अपि जनः त्रिकालदर्शी इव फलादेशं कर्तुं शक्नोति तच्चात्रं होराशास्त्रम् अपि उच्यते। आङ्ग्लभाषायां होरा शब्दस्य अर्थः हवर् भवति। एवमत्र एकस्मिन् दिने अहोरात्रे वा 24 घण्टात्मकाः होराः भवन्ति इति। अर्थात् सामान्यतः यद् अस्माकं जीवने भविष्यति तत्तु दिवाकाले भवति, सन्ध्याकाले भवति अथवा रात्रिकाले भवति। सूर्योदयात् सूर्यास्तं यावत् दिवाकालः, सूर्यास्तात् सूर्योदयं यावत् रात्रिकालः। यत्किमपि शुभं वा अशुभं वा यद् घटति जीवने तत्तु दिवाकाले रात्रिकाले वा घटते। अतः अहोरात्रसम्बद्धमेव होरा भवति। अग्रे दिवायां वा रात्रौ वा किं भविष्यति इति फलचिन्तनं होरायां क्रियते। अर्थात् अहोरात्रकाले जन्यशुभाशुभफलस्य चिन्तनम् अत्र क्रियते इति अहोरात्रात् होरा सम्बन्धः। अतः अहोरात्रशब्दात् एव होराशब्दस्य निष्पत्तिः इति चिन्तनमत्र। पुरातनकाले पितामह वसिष्ठ नारद गर्ग पराशरादि पूर्वाचार्यैः ज्योतिषशास्त्रस्योपरि ये ग्रन्थाः संरचिताः तान् सर्वान् विलोक्य आचार्य वराहमिहिरः तस्मात् ग्रन्थात् सारतत्वं संगृह्य स्वबुद्ध्या प्रतिभया वा नूतनरीत्या विभिन्नछन्दोऽलङ्कारैः श्लोकान् निर्माय एकं बृहत्तमग्रन्थं होराशास्त्रं संरचितवान्। तद्यथा होराशास्त्रं वृत्तैर्मया निबद्धन् निरीक्ष्य शास्त्राणि यत्तस्याप्यार्याभिः सारमहं सम्प्रवक्ष्यामि इति अनेन एव उक्तमस्ति। किन्तु एतत् वचनं तावत् लघुजातके लभ्यते, न तु बृहज्जातके। यतोहि आर्याछन्दसि रचितं वर्तते लघुजातकं, न तु बृहज्जातकं। किन्तु तत्र सारभूतं बृहज्जातकस्य सारः लघुजातकमिति वक्तुं शक्यते। ग्रन्थद्वयमपि तेनैव रचितम् इति कृत्वा एतदत्रापि अन्वयः भवितुमर्हति। पुनः अस्य ग्रन्थस्य नामकरणविषयेपि बहुधा विचाराः सन्ति। यत् वराहमिहिरस्य ये अनुयायिनः शिष्याः आसन् ते ग्रन्थस्य नाम परिवर्तनं कृत्वा बृहज्जातकम् इति संज्ञां प्रदत्तवन्तः इति। वस्तुतः तस्य होराशास्त्रम् इत्येव पूर्वं मिहिरेण नामकरणं दत्तं, किन्तु ततः परं तेषां शिष्याः ये सन्ति ते बृहज्जातकम् इति नामकरणं कृतवन्तः इति। यतोहि साक्षात् बृहज्जातकम् इति नाम ग्रन्थे न लभ्यते, किन्तु होरा इति बहुधा उल्लेखः दृश्यते। अतः तेन होराशास्त्रम् इति लिखितं, किन्तु तच्छिष्यैः नामकरणं बृहज्जातकम् इति कृतम् इत्यपि उल्लेखः क्वचित् दृश्यते। अत्र किञ्चित् अहं वेगेन गच्छन् अस्मि, यतोहि अस्माकं प्रधानं लक्ष्यं वर्तते ग्रन्थाध्ययनं, तत्र विद्यमानस्य ज्ञानस्य अर्जनम्। एतत्तु पीठिकारूपेण अस्ति इति कृत्वा किञ्चित् शीघ्रं गच्छन् अस्मि। पुनः अस्य शास्त्रस्य महिमा विषये उक्तमस्ति वेदाङ्गज्योतिषे। तद्यथा यथा शिखा मयूराणां नागानां मणयो यथा तद्वद्वेदाङ्गशास्त्राणां ज्योतिषं मूर्ध्नि संस्थितम्
ज्योतिषं मूर्ध्नि वर्तते इत्यपि पाठभेदः अस्ति, मूर्ध्नि संस्थितम् इत्यपि अस्ति। वस्तुतः ज्योतिषं नाम ज्योतींषि ग्रहनक्षत्राणि। ज्योतिः इत्युक्ते प्रकाशः, प्रकाशः येषु वर्तन्ते ते तानि ज्योतींषि। तानि कानि इत्युक्ते ग्रहाः नक्षत्राणि, तेषु प्रकाशः वर्तते इति कृत्वा ज्योतींषि पदेन ग्रहनक्षत्राणि अभिधीयन्ते। तेषाम् उपरि कृतं शास्त्रम् अथवा तान् अधिकृत्य तेषामेव आधारेण ग्रहाणां नक्षत्राणाम् आधारेण यत् शास्त्रं कृतं तच्छास्त्रं ज्योतिषम् इति ज्योतिष शब्दस्य अथवा शास्त्रस्य निर्वचनम् इति वक्तुं शक्यते। तत्तादृशस्य ज्योतिषस्य महिमा एवम् उक्तमस्ति। यथा मयूराणां शिखा नागानां मणिः शोभते इत्युक्ते तेषां श्रेष्ठत्वम् अथवा सौन्दर्यम् अथवा तत्तादृशशोभां वर्धयन्ति, तद्वदेव वेदाङ्गशास्त्रेषु ज्योतिषस्य स्थानं मूर्ध्नि वर्तते। अस्य कारणादेव शोभा वेदस्य अथवा अन्येषां वेदाङ्गानां शोभा वर्धते इति अभिप्रायः। एतत्तु वेदाङ्गज्योतिषे उक्तमस्ति एवं। पुनः ज्योतिषं वेदाङ्गेषु अन्यतमम् इति तु भवन्तः जानन्ति। अस्माकं श्रद्धा वर्तते यत् ज्ञाननिधिः वेदः, किन्तु वेदस्य ज्ञानं न सुलभसाध्यम्। अतः वेदस्य अर्थं ज्ञातुं षडङ्गानि प्रवृत्तानि, तानि च शिक्षा, कल्पः, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषं च। एतत् कोशेपि एवम् उक्तमस्ति, शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा कल्पश्चेत् षडङ्गानि वेदस्याहुर्मनीषिणः इति प्रसिद्धं वचनं। तेषु ज्योतिषस्य स्थानं मूर्ध्नि वर्तते, शिरसि वर्तते, अर्थात् अस्य श्रेष्ठत्वम् अस्ति इति अस्य अभिप्रायः। पुनः इदं शास्त्रं स्कन्धत्रयात्मकं। सिद्धान्तसंहिता होरा रूपस्कन्धत्रयात्मकं वेदस्य निर्मलं चक्षुर्ज्योतिषशास्त्रमकल्मषम् इति अत्र अस्ति। ज्योतिषशास्त्रम् अनुत्तमम् इत्यपि पाठभेदः वर्तते। तत्र संशयः उदेति, ज्योतिषशास्त्रम् अनुत्तमम् इत्यत्र अनुत्तमम् इति कथं? सामान्यतः अस्माकं चिन्तनम् एवं भवति, अनुत्तमम् इत्यनेन न उत्तमम् अर्थात् अधमम् इति भवति। वस्तुतः तथा नास्ति। अत्र अनुत्तमम् इत्यस्य पदच्छेदः अथवा समासः न विद्यते उत्तमः अस्मात् अनुत्तमम् इति भवति। अर्थात् अस्यापेक्षया इतोपि उत्तमम् इति किमपि नास्ति, तदनुत्तमम् इति शब्देन उच्यते। एवं अत्र सिद्धान्त संहिता होरारूपं स्कन्धत्रयात्मकम् इदं शास्त्रम्। अर्थात् अस्य शास्त्रस्य स्कन्धत्रयं, स्कन्धः इत्यनेन भागः इत्यर्थः, प्रधानभागत्रयम् इत्युक्ते ज्योतिषं त्रिधा विभक्तमस्ति अग्रे, सिद्धान्तभागः, संहिताभागः, होराभागः इति। एवं स्कन्धत्रयेण युक्तम् एतत् वेदस्य निर्मलं चक्षुः, स्पष्टचक्षुः। तत्र वेदाङ्गेषु अपि प्रत्येकस्यापि वेदाङ्गस्य अङ्गकल्पना कृतमस्ति। हस्तौ कल्पोदपठ्यते इति, व्याकरणस्य मुखत्वम्, एवं प्रत्येकस्यापि वेदाङ्गस्य एका एका अङ्गकल्पना वर्तते। तत्र ज्योतिषस्य तावत् नेत्राङ्गत्वं, यतोहि ज्योतिषं प्रत्यक्षं शास्त्रं, यतोहि अत्र यद् सूर्योदयः, सूर्यास्तः, ग्रहणम् इत्यादयः ये विचाराः ते सर्वेपि दृग्गोचरीभूताः। पुनः यदस्माभिः पञ्चाङ्गम् इत्युच्यते, तिथिर्वासरनक्षत्रं योगः करणमेव च, इमानि पञ्च अङ्गानि तावत् पञ्चाङ्गानि इति। एतानि अपि आकाशे दृश्यन्ते, यतोहि का नाम तिथिः भवद्भिः पूर्वं पठितं। तिथिर्नाम सूर्यचन्द्रयोरन्तरं, सूर्यचन्द्रयोर्मध्ये कति अंशात्मकं कलात्मकं वा अन्तरं भवति, तेन का तिथिः इति अस्माभिः साधयितुम् अथवा द्रष्टुं शक्यते। अतः प्रत्यक्षसिद्धं, तिथिः प्रत्यक्षसिद्धा, वासरः प्रत्यक्षसिद्धः, नक्षत्रं प्रत्यक्षं सिद्धं, यस्मिन् नक्षत्रे चन्द्रः तिष्ठति तन्नक्षत्रं नित्यनक्षत्रमिति। एवं पञ्चाङ्गानि अपि प्रत्यक्षानि, ग्रहणं प्रत्यक्षं, चन्द्रशृङ्गोन्नतिः इत्यादयः विचाराः प्रत्यक्षम्। अतः अस्य प्रत्यक्षं शास्त्रमित्यपि व्यवहारः वर्तते। अतः प्रत्यक्ष साधनीभूतः यः वर्तते तत् नेत्राङ्गम्। अतः वेदस्य नेत्रत्वम् अस्य ज्योतिषस्य वर्तते। अतः वेदस्य निर्मलं चक्षुः, ज्योतिषशास्त्रम् अकल्मषं, दोषरहितम् इति। अत्र अस्य श्रेष्ठत्वकथनवचनानि इमानि, यथाशिखा मयूराणां सिद्धान्तसंहिता इत्यादिकम्। पुनश्च अन्यत्र केरलप्रदेशेषु एतत् यद् स्कन्धत्रयात्मकं वर्तते, पञ्चस्कन्धात्मकमपि वर्णयन्ति, किन्तु अयं गौणपक्षः। यथा पञ्चस्कन्धमिदं शास्त्रं होरा गणितसंहिताः केरलिशकुनश्चेति ज्योतिषशास्त्रमुदीरितम् इति एवमपि लभ्यते। अत्र पञ्चविभागः कथम् इत्युक्ते होरा, गणितः, संहिता, पुनः केरली, शकुनः। केरली इत्यनेन प्रश्नशास्त्रमिति सामान्यतः। एवं पञ्चविभागं केचन कुर्वन्ति, किन्तु शकुनभागः संहितायां, प्रश्नभागः फलचिन्तने भवति, प्रश्नचिन्तनेपि फलचिन्तनमेव भवति कृत्वा तस्य अन्तर्भावः होरायाम् इति भवितुमर्हति। पुनः अस्य शास्त्रस्य प्रवर्तकाः 18 जनाः सन्ति। ते के इत्युक्ते सूर्यः पितामहो व्यासो वसिष्ठोत्तिः पराशरः कश्यपो नारदो गर्गो मरीचिर्मनुरङ्गिराः रोमशः पौलिशश्चैव च्यवनो यवनो भृगुः शौनकोऽष्टादशश्चैते ज्योतिषशास्त्रप्रवर्तकाः इति। इमे 18 ऋषयः अथवा ऋषितुल्याः ये सन्ति ते अस्य शास्त्रस्य प्रवर्तकाः। इत्युक्ते तेषां योगदानं
बहुधा अत्र शास्त्रेषु तत्र तत्र उपलभ्यते अथवा वर्तते। अतः तेषाम् 18 जनानामपि प्रवर्तकत्वं वर्तते। ते के इत्युक्ते क्रमेण सूर्यः प्रसिद्धः, पितामहः इत्यनेन ब्रह्म इत्यर्थः, व्यासः, वसिष्ठः, अत्रिः, पराशरः, कश्यपः, नारदः, गर्गः, मरीचिः, मनुः, अंगिरा, रोमशः, पुलिशः अथवा पौलिशः उभयतापि वर्तते पाठभेदः, यवनः, यवनः, भृगुः, शौनकः इति। अत्र यवनाचार्यः इति सामान्यतः लेञ्चाः इति क्वचित् उपलभ्यते, क्वचित् ग्रीक् देशे अपि ज्योतिषस्य चिन्तनं बहुधा आसीत् तस्मिन् काले। तत्रापि ज्योतिषविषये इत्युक्ते आस्ट्रानमि पुनः आस्ट्रालजि उभयत्रापि तत्रापि चिन्तनं बहुभिः कृतम् आसीत्। ततः केचन विचाराः स्वीकृताः। अतः हरि ओम्। ततः अपि केचन विचाराः स्वीकृताः। मध्ये मध्ये ध्वनिभङ्गः अस्ति। एवं वा? सर्वेषां कृते एवं जायमानमस्ति वा? अहं तु निरन्तरं शृणोमि। इदानीं न शृणोमि। सम्यक् अस्ति। तर्हि मम दोषः नास्ति, नेट् स्लो स्यात्, किञ्चित् कृपया चिन्तयन्तु। अस्तु, इदानीम् अत्र ग्रीक् देशेपि यथा एस्ट्रानमि खगोलविषये तत्रापि जनाः बहु चिन्तनं कृतवन्तः आसन् तस्मिन्नेव काले। अतः तस्मात् अपि केचन विचाराः स्वीकृताः। तत्तत्यान् विचारान् यवनशब्देन अत्र स्मृतम् अथवा स्वीक्रियते अस्माभिः इति क्वचित् उल्लेखः दृश्यते। पुनः संहितायामपि लेञ्चो यवनास्तेषु सम्यक् शास्त्रमिदं स्थितम् इति बृहत्संहितायां वदति वराहमिहिरः एव। तेषु अपि एतत् शास्त्रं सम्यक् आसीत् इति। महोदय, एकः प्रश्नः अस्ति। यत् एतादृशप्रमाणाः लभ्यन्ते वा, यत् ते समकालीनः आसीत् वा न वा, ते कः पुरातनः इति? तत्तु इतिहास ज्योतिषशास्त्रस्य इतिहासः इत्यस्मिन् पुस्तके सामान्यतः द्रष्टुं शक्यते। प्रायः अग्रिमे वर्षे तत् सिलेबस् मध्येपि अस्ति इति भाति। अग्रिमवर्षे वा तदग्रिमवर्षे वा विशारदायाम् अस्ति ज्योतिषशास्त्रस्य इतिहासः इति। तत्र एतेषां कालः पुनः अन्येषां कालः इत्यादिकं चिन्तितं वर्तते। तत्र अस्माभिः द्रष्टुं शक्यते। यत् पदानि लभ्यन्ते वा यवन ग्रीक् भाषायाः, किम् अन्यत् प्रमाणाः सन्ति एतद्विषये? तदेव प्रमाणं ज्योतिषशास्त्रस्य इतिहासः इति। त्रयः चत्वारः वा जनाः तद्विषये चिन्तनं कृतवन्तः। तेषां लेखनादिकम् अथवा ग्रन्थादिकं पश्यामश्चेत् तद्विषये इतोपि चिन्तयितुं शक्यते। धन्यवादः। अस्तु, इदानीम् अस्य वेदाङ्गत्वम् अस्ति इति वयं तु ज्ञातवन्तः, किन्तु वेदाङ्गत्वं कथं? यतोहि वेदाङ्गत्वं किमर्थम् उक्तम् इत्युक्ते वेदस्य अर्थं ज्ञातुम् अथवा वेदस्य साक्षात् सम्बन्धः यस्य अस्ति तस्य वेदाङ्गत्वं भवितुम् अर्हति। किन्तु ज्योतिषस्य वेदाङ्गत्वं कथम्? इदानीं व्याकरणस्य अस्ति, तत्र सामान्यतः संशयः न भवति। यतोहि वेदस्य अर्थं ज्ञातुं तत्र सन्धि समास कारक इत्यादिकं ज्ञानम् अपेक्षते। पुनः सुबन्त तिङन्तशब्दानां ज्ञानं, लकारज्ञानम् इत्यादिकम् अपेक्षते एव। तेषां विना अर्थज्ञानम् अशक्यमेव। अतः व्याकरणं वेदाङ्गत्वम् इत्यत्र कस्यापि विप्रतिपत्तिः न भवति। किन्तु ज्योतिषस्य कथं वेदाङ्गत्वं? वेदस्य अर्थं ज्ञातुं ज्योतिषं कथं सहकरोति इति बहूनां प्रश्नः भवितुमर्हति, अथवा अस्माकमपि जिज्ञासा भवितुमर्हति। तस्य उत्तररूपेण इदं वाक्यं वर्तते आचार्यभास्करस्य सिद्धान्तशिरोमणौ, यथा वेदा हि यज्ञार्थमभिप्रवृत्ताः कालानुपूर्व्या विहिताश्च यज्ञाः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेदयज्ञं स वेदयज्ञान् इत्यपि अस्ति, यज्ञम् इत्यपि अस्ति। अर्थात् वेदेषु तत्र तत्र बहुत्र यागाः प्रतिपादिताः। अग्निष्टोमयागः, दर्शपूर्णमासयागः इत्यादयः बहवः श्रौतयागाः प्रतिपादिताः। ते च यागाः कालस्य आधारेण विहिताः। यदा कदापि अस्माकम् इच्छा जागर्ति तदा अहं करोमि। इदानीं रात्रौ मम इच्छा जाता एतद् यागं करोमि, तर्हि कर्तुं शक्नोमि वा? तथा कर्तुं न शक्यते। यतोहि दर्शपूर्णमासयागः इति अस्ति। दर्शयागः पूर्णमासः इति। दर्शयागः कदा कर्तव्यः? यदा दर्शः भवति तदा दर्शयागः। दर्शो नाम कः? दर्शसूर्येन्दुसङ्गमः। यदा सूर्यचन्द्रयोः सङ्गमः भवति तदा दर्शः भवति। दर्शः इत्युक्ते अमा इत्यर्थः, अमावास्या। यदा सूर्यचन्द्रयोर्मध्ये अन्तरमेव न भवति तदा अमान्तकालः। तद् ज्ञानं यदा अमा भवति इति ज्ञानं कस्मात् जायते? ज्योतिषशास्त्रात् जायते। पुनः पौर्णमासी इति अस्ति, तत् पूर्णिमायां कर्तव्यं। पूर्णिमा कदा भवति? यदा सूर्यचन्द्रयोर्मध्ये 80-100 अंशाः भवन्ति तदा पूर्णिमा भवति। तद् कदा भवति इति केन ज्ञायते? ज्योतिषशास्त्रात् ज्ञायते। एवं वेदेषु यज्ञाः अभिप्रवृत्ताः। वेदार्थमेव यज्ञार्थमेव वेदाः प्रवृत्ताः इत्युक्ते वेदानां प्रधानं लक्ष्यं यज्ञाः इति अत्र अभिप्रायः। इत्युक्ते न केवलं यज्ञाः, किन्तु यज्ञाः अपि प्राधान्येन प्रतिपादिताः। ते च यज्ञाः कालस्य आधारेणैव विहिताः। कालविधानशास्त्रम् एतत्। अतः अस्य ज्योतिषस्य वेदाङ्गत्वं। तद् कालज्ञानं ज्योतिषशास्त्रात् भवति इति कृत्वा अस्य वेदाङ्गत्वं प्राप्तम् इति। अत्र एवमस्ति। अन्यत्र अन्यः श्लोकः, वेदास्तावत् यज्ञकर्म प्रवृत्ता यज्ञाः प्रोक्तास्ते तु कालाश्रयेण
शास्त्रादस्मात् कालबोधो ये तस्यात् वेदाङ्गत्वं ज्योतिषस्योक्तमस्मात् इत्यपि वर्तते। आशयः समानः उभयत्र। एवं ज्योतिषशास्त्रस्य सामान्यपरिचयम् इत्युक्ते ज्योतिषम् इति कथं, ज्योतिषे ग्रहनक्षत्राणि तान्यधिकृत्य कृतं शास्त्रं ज्योतिषमिति, तस्य अङ्गत्रयत्वं सिद्धान्तसंहिता होरा इति, पुनः अस्य श्रेष्ठत्वं यथाशिखामयूराणाम् इत्यस्मिन् श्लोके एवमुक्तं, पुनः होराशब्दस्य निष्पत्तिः कथम् अभूत् इति अस्माभिः दृष्टं, पुनः अस्य वेदाङ्गत्वं कथम् इत्यपि अस्माभिः एतावत्पर्यन्तं दृष्टम्। इदानीं ग्रन्थप्रवेशः। अस्य ग्रन्थस्य नाम होराशास्त्रं बृहज्जातकं वा वर्तते, वा इत्यनेन अथवा, यथा मया पूर्वमुक्तम् अनेन वराहमिहिरेण ग्रन्थे तावत् होराशास्त्रम् इत्येव लिखितमस्ति, किन्तु अनुयायिनः ये शिष्याः ते बृहज्जातकम् इति नामकरणं कृतवन्तः इति। अयं ग्रन्थः ज्योतिषशास्त्रस्य होरास्कन्धस्य अन्तर्गतः अत्यन्तप्रसिद्धग्रन्थः अपि वर्तते। दक्षिणभारते तावत् बृहज्जातकं विना फलचिन्तनं नास्ति इत्येव। अत्र तु बृहज्जातकं प्रश्नमार्गः, एतद् उभयम् आधारभूतम्। एतयोः आधारेणैव 90% फलचिन्तनं भवति। प्रायः उत्तरभारते तावत् बृहत्पराशरहोराशास्त्रस्य माहात्म्यं वर्तते, तेषाम् आदरमपि अधिकं वर्तते, किन्तु प्रसिद्धिः तु बृहज्जातकस्य वर्तते इत्यत्र नास्ति संशयः। अस्य ग्रन्थस्य अध्ययनानन्तरं सामान्यः मनुष्यः फलादेशकरणे सक्षमो भविष्यति, यतोहि अस्य ग्रन्थस्य महत्त्वम् अत्यधिकं वर्तते इति। अस्य बृहज्जातकस्य टीका यद्यपि अनेकासु भाषासु वर्तते, तथापि ग्रन्थस्य भट्टोत्पलनाम्ना संस्कृतटीका अतीव प्राचीना सुप्रसिद्धा अस्ति। वस्तुतः अस्य प्रसिद्धानि व्याख्यानानि बहूनि सन्ति। भट्टोत्पलव्याख्यानं, रुद्रव्याख्यानं, दशाध्यायीव्याख्यानं, नौकाव्याख्यानम् एवं बहुधा वर्तते, किन्तु अध्ययने तावत् बहुत्र भट्टोत्पलव्याख्यानं वर्तते, यतोहि अवगमने सुलभम् इति। किन्तु दशाध्यायीव्याख्यानं बहु विषयविस्तारः, इत्युक्ते अत्यन्ततलस्पर्शितया एकैकम् अक्षरमपि स्वीकृत्य बहुत्र चिन्तनं कृतं दृश्यते। तत्तु आरम्भिकस्तरे क्लेशाय एव, तथा भट्टोत्पलं सुलभम् इति कृत्वा बहुत्र तदेव स्वीक्रियते। एषा सर्वत्र आदृता वर्तते। बृहज्जातकग्रन्थस्य महत्त्वम् अवलोक्य प्रश्नमार्गकारस्य टीकाकारेण स्वग्रन्थे उल्लिखितं यत् वराहमिहिराचार्यस्य मुखात् विनिसृतं होराशास्त्रं यः दैवज्ञः स्वकण्ठे मालावत् धरति तस्य शोभा सर्वदा सर्वत्र विद्वत्सभासु वर्धते इति। मालामिव आदधाति दैवविदः स्वकण्ठे इति प्रश्नमार्गे वर्तते। आहत्य अस्मिन् ग्रन्थे 28 अध्यायाः सन्ति। श्लोकानां संख्या 9+400। एवं तत्र प्रत्येकस्य अध्यायस्य नाम, तत्र विद्यमानविषयाः सामान्यतः अत्र दत्ताः, तत्र भवन्तः पठितुं शक्नुवन्ति इति भाति। अहम् अग्रे गच्छामि। ग्रन्थकर्तुः परिचयः। बृहज्जातकस्य अन्ते एव सः तस्य विषये किञ्चिदिव वदति। आदित्यरासतनयस्तदवाप्तबोधः कापित्थके सवित्रलब्धवरप्रसादः आवन्तिको मुनिमतान्यवलोक्य सम्यक् होरां वराहमिहिरो रुचिराञ्चकार इति। अस्य पितुः नाम आदित्यदासः इति, तस्य तनयः अयं तदवाप्तबोधः, तेनैव आरम्भिकं ज्ञानं प्राप्तवान्। पुनः कापित्थके सवित्रलब्धवरप्रसादः, सवित्रलब्धवरप्रसादेन सूर्यात्, सविता सूर्यः, तेन वरम् अपि प्राप्तवान्। कुत्र? कापित्थके इत्युक्ते कापित्थकाख्ये नगरे तेन सूर्यस्य उपासना कृता, तेन तत्र ज्योतिषशास्त्रस्य विशेषज्ञानं तेन प्राप्तं। ततः परम् आवन्तिको मुनिमतान् अवलोक्य सम्यक्। अयम् आवन्तिकः इत्युक्ते स्वम् आवन्तिकम् इति कथयति। आवन्तिकजनपदात् आवन्तिकजनपदसम्बद्धः अयं वराहमिहिरः इति। सः मुनिमतान् सम्यक् अवलोक्य, मुनिमतान् इत्युक्ते पूर्वतन आचार्याणां मतं, पूर्वरचितग्रन्थान् सम्यक् पठित्वा ज्ञात्वा इत्यर्थः। वराहमिहिरः रुचिरां होरां चकार। रुचिराम् इत्युक्ते शोभायुक्ताम् अर्थपूर्णां होरां चकार, अरचयत्। होराम् इत्यनेन होराशास्त्रं, यथा पूर्वमुक्तम्, अनेन स्वग्रन्थस्य नाम होराशास्त्रम् अथवा होरा इत्येव कथयति इति स्वविचारम् एवं प्रकटयति। जन्मपरिचयः ग्रन्थकर्तुः। प्राचीनग्रन्थानुसारं वराहमिहिरस्य समुत्पत्तिसमयः 7+400तमशकवर्षः। पुनः तस्य दिवङ्गतिः शके वर्षे अभूत् इति। अत्र पुनः जन्म चैत्रमासस्य शुक्लदशम्यां तिथौ द्वादशवादने मध्याह्नसमये अभिजिन्मुहूर्ते सिंहलग्नोदये वा सञ्जातः। वा इत्यनेन तत्र निष्ठप्रचं नास्ति, किन्तु क्वचित् शोधलेखनादिषु, शोधग्रन्थेषु तस्य एवं स्यात्। अन्यत्र पञ्चसिद्धान्तिकादिषु उदाहरणप्रसङ्गः अथवा सन्दर्भानुसारम् एवं स्यात् इति ऊहा कृता प्रायः। अतः अत्र वा इति पदप्रयोगः दृश्यते। पुनः अस्मिन् विषये एका कथा वर्तते यत् तद् प्रबन्धचिन्तामणौ एकस्मिन् प्रसङ्गे एवं कथा आगच्छति। एकदा वराहमिहिरः अरण्ये भ्रमणसमये प्रस्तरस्य उपरि, अर्थात् शिलायाः उपरि लघु प्रस्तरेण एकं लग्नचक्रं निर्मितवान्।
इत्युक्ते कुण्डलीं निर्मितवान् किमपि चिन्तयन् आसीत् एवं भवितुमर्हति वा इति वयमपि यदा अध्ययनसन्दर्भे कुण्डली इत्यादिकं निर्मीय किञ्चित् चिन्तनं कुर्मः खलु तद्वदेव सोऽपि कृतवान् स्यात् किन्तु तदा तु लेखनी पुस्तकम् इत्यादिकं नासीत् इति कृत्वा लघु शिलाखण्डस्य उपरि एकं लग्नचक्रं निर्मितवान् तदनन्तरं तस्मात् स्थलात् अन्यत्र गतवान् किमपि चिन्तयन् अग्रे गतवान् किन्तु किञ्चित् समयानन्तरं स्मरणपथे आगतं यत् मया तस्य सम्मार्जनं न कृतं पुनः सः प्रत्यागमिष्यति तस्मिन् स्थले तदा तत्र एकः सिंहः तस्य उपरि अर्थात् लग्नचक्रस्य उपरि उपविष्टवान् पुनः सः सिंहस्वरूपः सूर्यदेवस्य आसीत् अतः सः वरं दत्तवान् प्रकटितवान् इति तत्र वर्णन वर्तते सत्यासत्यता किमिति न जानीमः किन्तु कथा तु वर्तते तत्र प्रमाणम् एवं अस्ति लग्नं विमृजन् सिंहरूपमपहाय प्रत्यक्षीभूतरविरेव इत्यादिकम् आहत्य मिहिरप्रसादात् इति श्लोकभागः पुनः वराहमीरा इति प्रसिद्धां श्रीनन्दनपतेः परमां मान्यतां दधानो वराही संहितेति नवीनं ज्योतिषशास्त्रं रचितवान् इत्यपि लभ्यते पुनः तस्य कृतिविचारे वक्तव्यं चेत् स्कन्धत्रये अपि तस्य ग्रन्थाः वर्तन्ते सिद्धान्तभागे संहिताभागे होराभागे सिद्धान्तभागे तावत् पञ्चसिद्धान्तिका इति प्रसिद्धः ग्रन्थः पञ्चसिद्धान्तिका इति किमर्थम् इत्युक्ते सिद्धान्तस्य पञ्चभागाः वर्तन्ते तान् पञ्चभागानपि सम्यक् अवलोक्य अयं सम्यक् ग्रन्थं रचितवान् इति तत् पञ्चसिद्धान्ताः के इत्युक्ते ब्रह्मसिद्धान्तः वसिष्ठसिद्धान्तः रोमकसिद्धान्तः पौलिशसिद्धान्तः सौरसिद्धान्तः एवं पञ्चभागाः वर्तन्ते ब्रह्मसिद्धान्त इत्यस्य ब्रह्मस्फुटसिद्धान्तः इत्यपि वसिष्ठसिद्धान्तः रोमकसिद्धान्तः पौलिशसिद्धान्तः सौरसिद्धान्तः इत्यनेन सूर्यसिद्धान्तः इति यः ग्रन्थः वर्तते सः एवं पञ्चरीतयः भागाः सिद्धान्तस्य तेषां पञ्चानामपि सम्यक् अध्ययनं कृत्वा अवलोक्य पञ्चसिद्धान्तिका इति एकं ग्रन्थं रचितवान् सिद्धान्तग्रन्थे पुनः संहितायां तावत् बृहत्संहिता इति बहु प्रसिद्धः वर्तते पुनः होरायां बृहज्जातकं वर्तते एवं एते प्रधानाः ग्रन्थाः बृहत्संहिता अयं ग्रन्थः ज्योतिषशास्त्रस्य संहितास्कन्धान्तर्गतः सर्वोत्तमः बृहत्तमश्च यतोहि बृहज्जातकं पञ्चसिद्धान्तिका वा यावान् वर्तते तस्यापेक्षया बृहत्संहिता बहु दीर्घं वर्तते यतोहि अस्मिन् ग्रन्थे सर्वस्मिन् विषये वर्णनमस्ति एवमेव होरास्कन्धे आचार्यस्य सर्वोत्तमग्रन्थः बृहज्जातकम् इदं बृहज्जातकं वर्तमानसमाजे विशिष्टस्थानं बिभर्ति अयं ग्रन्थः जातकशास्त्रस्य अत्युत्तमग्रन्थत्वेन स्वीकृतः ग्रन्थेऽस्मिन् 28 अध्यायाः वर्तन्ते अत्र ज्योतिषशास्त्रस्य मूलभूतविषयाः नक्षत्रग्रहराशिभावानां सम्यक् परिचयः तथा तेषां बलाबलनिरूपणं कुण्डल्याधारेण विभिन्नयोगानां विवरणं मृत्युं यावत् समस्तविषयाः मरणानन्तरं भिन्नभिन्नलोकानां गतिः नष्टजातकोद्धारः ज्येष्ठानस्वरूपविचारश्च वर्तते सामान्यतः बृहज्जातके किं किम् अस्ति इति अग्रे दत्तम् अनेन सम्पर्कः साधितः ग्रन्थेन साकं पुनः लघुजातकं विवाहपटलं योगयात्रा जातकार्णवं समाससंहिता बृहद्योगयात्रा दैवज्ञवल्लभ विवाहखण्डं दिक्कयिनी यात्रा मयूरचित्रकश्च अस्य ग्रन्थाः वर्तन्ते एवम् अस्य कृतिविचारः अनेन आरम्भिकपरिचयः इत्युक्ते ग्रन्थपरिचयः शास्त्रपरिचयः सामान्यतः एतावता अत्र प्रतिपादितः ततः परं मङ्गलाचरणं वर्तते मङ्गलाचरणं मया पूर्वं प्रथमकक्षायां किञ्चिदिव आरभ्य द्वितीयकक्षायां तदेव वर्णितमस्ति यथा मया उक्तं तत्र बहु विस्तरेण व्याख्यानं वर्तते तत्र मङ्गलश्लोकस्य भवद्भिः एकवारं पठितं स्यात् एतावत्पर्यन्तं पाठितेषु विषयेषु यदि यत्र कुत्रापि संशयः अस्ति चेत् प्रष्टुमर्हन्ति सौत् इण्डिया बृहज्जातकम् अन्यं महोदय एकवारं ग्रन्थस्य नाम वक्तुं शक्यते वा सौत् इण्डिया मध्ये बृहज्जातक प्रश्नमस्ति तत्र प्रश्नमार्गे प्रश्नसम्बद्धं चिन्तनम् आधिक्येन वर्तते तत्र बृहज्जातकस्य वचनानि अपि प्रश्नचिन्तने मिलितम्
अवशिष्टानां ग्रन्थानां 10% इति सामान्यतः वक्तुं शक्यते। इत्युक्ते सामान्यतः मया उक्तं एतदेव परीक्षायां 90% एतदेव स्वीकुर्वन्ति इति न, तावत् प्राधान्यम् अस्ति अस्मिन् भागे तयोः इति अभिप्रायेण मया उक्तं। यथा तत्र नैककिरणः इत्यनेन अथवा सहस्रकिरणः इति सूर्यस्य नाम, तत्र सहस्रशब्देन किम् आधिक्यमित्यर्थः। अत्र मया यद् 90% इति उक्तं तत्र आधिक्यमित्यर्थः, न तु एक्साक्ट् 90% अतः तथा न स्वीकर्तव्यं कृपया। Parashara, Horashastra, Brihajataka, like no conflicts of theories, right? Like as in they are the same. Like the fundamentals are the same in both, right? Like, कृपया संस्कृतभाषायां पृच्छन्तु इति निवेदनम्। Brihajatakam, Brihat Horashastra. बृहत् पराशर होराशास्त्र। Kshamapanam. So Brihat Parashara Horashastra Varamira. Etau Pustakau Kopi चिन्ताः वर्तन्ते समानं वा? बहवः विषयाः समानाः, क्वचित् भेदः दृश्यते, सर्वत्र इति न। 10% विषयेषु भेदः वर्तते, सर्वत्र भेदः नास्त्येव इत्यपि न, किन्तु सर्वत्र भेदः इत्यपि न, बहुत्र समानाः विषयाः। किन्तु बृहत्पराशर होराशास्त्रायां किमस्ति, प्रश्नोत्तररूपेण वर्तते, अनुष्टुप् छन्दसि अस्ति तथा रूपेण निरूपितम्। अत्र तथा नास्ति, साक्षात् विषयस्य उल्लेखः, अतः दैर्घ्यं नास्ति इति अयं वदति। धन्यवादः महोदय। इतोपि एका शङ्का महोदय, बृहज्जातकम् एवं प्रश्नमार्ग एतौ द्वौ पुस्तकौ वा एकः पुस्तकः अन्यस्य भागः इति? न, पृथगेव कर्तृभेदः अपि अस्ति, विषयभेदः अपि अस्ति। साक्षात् प्रश्नमार्गस्य लक्ष्यं प्रश्नचिन्तनं, बृहज्जातकस्य लक्ष्यं जातकचिन्तनं, किन्तु यः चिन्तनं करोति, प्रश्नचिन्तनं करोति यः दैवज्ञः, सः बृहज्जातकमपि प्रश्नचिन्तने स्वीकरोति दाक्षिणात्यः। पुनः यः जातकचिन्तनं करोति तत्र प्रश्नमार्गस्थान् विषयान् अपि सः स्वीकरोति, किन्तु लक्ष्यं भिन्नमेव। बृहज्जातकस्य लक्ष्यं जातकचिन्तनं, प्रश्नमार्गस्य लक्ष्यं प्रश्नचिन्तनं, कर्तृभिन्नत्वमपि अस्ति। अस्य बृहज्जातकस्य रचयिता वराहमिहिरः, तत्र प्रश्नमार्गस्य रचयित्वविषये चिन्तनमस्ति, मतभेदः अस्ति। अन्तिमप्रश्नः, वराहमिहिरः पराशरमुनिः आदिमः पराशरमुनिः एव, तत्र नास्ति संशयः। वराहमिहिरः ततः परम् आगतवान्, अतः एव सः वदति पूर्वाचार्याणां मतं विलोक्य इत्येव वदति। अहं किं साक्षात् विषयं भगवतः सम्मुखात् ज्ञातवान् इति तथा न वदति, पूर्वाचार्याणां मतं सम्यक् विलोक्य दृष्ट्वा तेषां साररूपं विषयम् अत्र अहं प्रतिपादयामि इत्येव कथयति। परन्तु पराशरमुनिः ब्रह्मश्रुतिः श्रोतुं कृत्वा पुस्तकं रचितवान् किल? साक्षात् पराशरः मुनिः एव खलु, ऋषिः, ऋषित्वम् अस्ति तस्मिन्। यतोपि पराशरः प्रोमिनेन्स्, तस्य पुस्तकं भारते किं न प्रोमिनेन्स् ददति? प्रश्नः अवगतः। यदि तथा अस्ति, ऋषित्वम् अस्ति पराशरस्य, तस्यैव महत्त्वं भवेत् खलु, किमर्थमस्य इति प्रश्नस्य आशयः। तत्र कारणम् एतदस्ति, विषयः उभयत्र समानः बहुत्र सामान्यतः, पुनः तेषां पराशरादीनां, पराशरस्य, जैमिनेः, गर्गस्य, नारदस्य यानि वचनानि तान्येव साररूपेण अत्र अयं कथयति। पुनः तत्र अन्यत्र विस्तृतिः अस्ति, बृहत्पराशर होराशास्त्रादिषु ग्रन्थेषु विस्तृतिः अस्ति, श्लोकाधिक्यम् अस्ति, अतः सर्वं कण्ठस्थीकरणं कृत्वा स्मरणे क्लेशाय, तेषां सर्वेषां श्लोकानां स्मरणं तत्तत् सन्दर्भे क्लेशाय भवति। पुनः तत्र अनुष्टुप् छन्दः इति कृत्वा किमुच्यते, एकात् परम् एकं श्लोकं साक्षात् आगच्छति इति नास्ति। क्वचित् प्रथमश्लोकात् परम् आरम्भे सम्यक् स्यात्, शताधिकश्लोकाः यदा भवन्ति ततः परं किं भवति, क्वचित् श्लोकः त्यज्यते, इत्युक्ते अनुक्रमणिका न स्मर्यते, यतोहि सर्वेपि श्लोकाः अनुष्टुपी एव भवन्ति इति कृत्वा। किन्तु यदि छन्दान्तरं वर्तते, यथा शिखरिणी अथवा स्रग्धरा, वसन्ततिलका इत्यादिषु कण्ठस्थीकरणं सुलभम् इति सामान्य अनुभवः, सर्वेषाम् एवमेव इति नास्ति, बहूनाम् अनुभवः एवमस्ति। अतः कण्ठस्थीकरणं सुलभः, अल्पश्लोकेन विषयबाहुल्यम् अस्ति इति कृत्वा फलचिन्तनं सुलभाय भवति इति अस्य महत्त्वं। न तु वराहमिहिरस्य ऋषित्वम् अथवा सः पूर्वजः अथवा देवतात्वम् इति तु नास्ति, तथा कृत्वा तस्य प्राधान्यं बृहज्जातकस्य इति नास्ति। प्रश्नस्य उत्तरं लब्धम् इति चिन्तयामि। धन्यवादाः। इत्युक्ते दाक्षिणात्याः पराशरं तिरस्कुर्वन्ति इति न कृपया चिन्तयन्तु। ओके। अथवा उत्तरभारतीयाः अन्यान् ग्रन्थान् सर्वथा न पश्यन्ति इत्यपि न। उत्तमः दैवज्ञः
ज्योतिषशास्त्रस्य सर्वान् ग्रन्थान् सम्यक् पठित्वा एव फलादेशं कुर्वन्ति किन्तु आदरः तस्य अनुभव सिद्धौ भिन्नानि भवन्ति इदानीं केशवोऽपि श्रेष्ठः शिवोऽपि श्रेष्ठः गणपतिः अपि श्रेष्ठः देवी अपि श्रेष्ठा किन्तु ते सर्वेपि देवाः एव केषां भारतीयानां सर्वेषां किन्तु वङ्गप्रदेशे देव्याः आराधनम् आधिक्येन क्रियते महाराष्ट्रे मराठजनाः गणपतिम् आधिक्येन उपासनं कुर्वन्ति तेन महाराष्ट्रीयाः देवीं किं तिरस्काररूपेण पश्यन्ति इति नास्ति खलु तद्वत् इति चिन्तयन्ति समीचीनं धन्यवादः देखिए जो पढ़ देता है कि आचार्यः आम्। एकः प्रश्नः अस्ति एतत् मूढप्रश्नः भवितुं शक्यते परन्तु यत् फलानि उक्तानि खलु अत्र बृहज्जातके वा होराशास्त्रे सर्वग्रन्थेषु हा। तत्र यद् उक्तं तत् वेदे यदुक्तं तत्रैव तदेव अत्र उक्तं वा अत्र पराशरः एव तस्य द्रष्टारः तथा नास्ति वस्तुतः वेदे द्रष्टारः न। ज्योतिषस्य प्रधानलक्ष्यं फलादेशः नास्त्येव एतत् अस्माभिः पूर्वं ज्ञातव्यं ज्योतिषस्य वेदाङ्गत्वं कथमागतं कालनिर्णयत्वात् न तु फलादेशकारणात् सत्यं सत्यं ज्योतिषस्य प्रधानं लक्ष्यं कालनिर्णयः यतोहि ग्रहणादिकालेषु सङ्क्रान्त्यादिकालेषु कृत कर्म अधिकं फलं प्रयाति इति ज्ञानदान तर्पणादि कर्म कर्तव्यं तदा तद् कालज्ञापनार्थम् एव प्रवृत्तम् इदं शास्त्रम् अतः ज्योतिषस्य प्रधानं लक्ष्यम् उद्देश्यं कालनिर्णयः न तु फलचिन्तनं किन्तु तत्र तत्र ग्रहाणां प्रभावः नक्षत्राणां प्रभावः अस्मासु वर्तते इति ऋषिभिः अनुभूतम् यतोहि पञ्चभूतात्मकम् इदं शरीरम् आम्। पञ्चभूतानाम् उपरि ग्रहाणां प्रभावः वर्तते तत्र एतत् प्रत्यक्षसिद्धं यत् पूर्णिमा अमा प्रभावः समुद्रे भवति तत् सर्वैः सामान्यतः अनुभूयन्ते अर्थात् जलस्य उपरि चन्द्रस्य प्रभावः इति सिद्धम् यदि जलस्य उपरि चन्द्रप्रभावः अस्ति अस्माकं शरीरे अपि जलमस्ति अस्माकम् उपरि अपि चन्द्रस्य प्रभावः भवेत् एवं पञ्चभूतात्मकम् इदं शरीरम् अतः ग्रहाः पञ्चभूतानाम् उपरि प्रभावं जनयन्ति तेन ग्रहाणां प्रभावः अस्मासु वर्तते इति ज्ञात्वा तदाधारेण अस्माकं जन्मसमयस्य अथवा आधानसमयस्य अथवा प्रश्नसमयस्य ग्रहाणां स्थितिवशात् एवं फलचिन्तनं कर्तुं शक्यते इति बहुकालं यावत् तेषां ध्यान जप तपादि प्रभावेण ते ज्ञातवन्तः तदेव ग्रन्थरूपेण ते आनीतवन्तः अतः एतत् फलचिन्तनं तावत् मुनिभिः प्रकल्पितम् अतः साक्षात् वेदे अस्ति उत नास्ति इति वक्तुं नाहं समर्थः किन्तु वेदेषु कालस्य आधारेण यज्ञाः विहिताः तत्तु सत्यं स्पष्टं तत् कालज्ञानार्थम् इदं शास्त्रं प्रवृत्तं पुनश्च इदानीम् उपलब्धाः वेदमन्त्राः ये सन्ति ते अल्पाः एव इदानीं ये वेदमन्त्राः उपलब्धाः तान् विहाय अपि बहुधा बृहत्रूपेण वर्तते किन्तु तेषां दृष्टारः नास्ति इदानीं सर्वे न दृष्टाः दृष्टाः अपि केचन लुप्ताः यतोहि शाखाः कति आसन् ऋग्वेदस्य यजुर्वेदस्य सहस्रवत्मा सामवेद इति सामवेदस्य सहस्रशाखाः सन्ति किन्तु इदानीम् अङ्गुलिगण्याः शाखाः एव उपलभ्यन्ते पाठ्यन्ते त्रीणि शाखाः एव सन्ति अन्याः शाखाः इदानीं नष्टाः एव तत्र फलितभागस्य विषयाः अपि आसीत् वा न वा इति कथं ज्ञातुं शक्नुमः वयम् अतः एतत्तु वक्तुं शक्यते ऋषिभिः चिन्तितमस्ति ऋषीणां तपः प्रभावः तेषां चिन्तनं तु अस्ति एव तेषां कारणादेव एतत् होरास्कन्धः संहितास्कन्धः इति भागद्वयमपि प्रवृद्धम् इति वक्तुं शक्यते कालनिर्णयार्थं प्रवृत्तस्य अस्य शास्त्रस्य शाखाद्वयं नूतनतया एतेषां चिन्तनकारणात् अङ्कुरितम् इति संहिता अङ्कुरिता मुनीनां चिन्तनद्वारा पुनः होरा अपि अङ्कुरिता मुनीनां चिन्तनद्वारा किन्तु तत्र वेदस्य आधारः वर्तते वा न वा वर्तते चेत् कः मन्त्रः कुत्र इति तु वक्तुं क्लेशाय एव स्यात् अस्तु समयः जायमानः अस्ति पुनः सार्धाष्टवादने इतोपि एका कक्षा अस्ति अतः अद्य अत्र उपसंहरामः अग्रिमकक्षायां तावत् पुनः ग्रन्थस्य उद्देश्यं प्रयोजनम् इत्यादिकं श्वः पश्यामः महोदय नमस्कारः महोदय कृपया रेकॉर्डिंग मध्ये न पश्यामि महोदय पूर्वतन कक्षायाः तत्र भवतां स्वाध्यायवेदी इत्यत्र LMS इत्यत्र अधः ग्रन्थस्य नाम भवति जो 43 इति तत्र अन्ते एकं नेत्रचिह्नं भवति तत्र नुदन्ति चेत् तत्र सर्वेषां पाठानां नामानि भवन्ति प्रत्येकस्यापि पाठस्य अधः अन्तर्जालीयकक्षा अथवा लैव् क्लास् इति भवति तत्र जॉइन सेशन इति शेड्यूल्ड् कक्षा भवति यदि कक्षा समाप्ता कंप्लीटेड इति भवति व्यू रिकॉर्डिंग इति भवति तत्र रिकॉर्डेड वीडियो द्रष्टुं शक्नोति महोदय रेकॉर्डिंग मध्ये ओन्ली 17/8/2026 रेकॉर्डिंग दृश्यते महोदय पूर्वतन कक्षाद्वयं रेकॉर्डिंग न दृश्यते महोदय इतः पूर्वं कक्षाद्वयमेव जातम् एषा तृतीया कक्षा एकमेव कक्षा रेकॉर्डिंग दृश्यते महोदय अस्तु पश्यामि एकवारं प्रायः मया स्थापितमिति चिन्तयामि न स्थापितं चेत् स्थाप्यते धन्यवादः महोदय महोदय कक्षाद्वयं दृश्यते महोदय दृश्यते खलु किञ्चित् स्क्रोल् करणीयं
तत्र किमासीत् आरम्भे मया शेर् करणे क्लेशः अनुभूतः Scroll card. मूर्तित्वे परिकल्पितस्य शब्दतो वत्मा पुनर्जन्मनाम् आत्मेत्यात्मविदां क्रतुश्च यजतां भर्तामरज्योतिषां लोकानां प्रलयोद्भवस्थिति विभुश्चानेकधा यश्रुतौ वाचन्न सददात्वनेककिरणस्त्रैलोक्यदीपोरविः। नमः सर्वेभ्यः, शुभरात्रिः। धन्यवादः महोदय।